त्वत्तीरे मणिकर्णिके हरिहरौ सायुज्यमुक्तिप्रदौ। वादन्तौ कुरुतः परस्परमुभौ जन्तोः प्रयाणोत्सवे। मद्रूपो मनुजोऽयमस्तु हरिणा प्रोक्तः शिवस्तत्क्षणात्। तन्मध्याद्भृगुलाञ्छनो गरुडगः पीताम्बरो निर्गतः। इन्द्राद्यास्त्रिदशाः पतन्ति नियतं भोगक्षये ये पुनः। जायन्ते मनुजास्ततोऽपि पशवः कीटापतङ्गादयः। ये मातर्मणिकर्णिके तव जले मज्जन्ति निष्कल्मषाः।